ಪಾರ್ಥಾಯ ಪ್ರತಿಬೋಧಿತಾಂ ಭಗವತೇನ ಸ್ವಯಂ ವ್ಯಾಸೇನ ಗ್ರಥಿತಾಂ ಪುರಾಣ ಮುನಿನಾ ಮಧ್ಯೆ ಮಹಾಭಾರತಂ ಅದ್ವೈತಾಮೃತವರ್ಷಿಣೀಂ ಭಗವತೀಂ ಅಷ್ಟಾದಶಾಧ್ಯಾಯಿನೀಂ ಅಂಬ ತ್ವಾಮನುಸಂದಧಾಮಿ ಭಗವದ್ಗೀತೆ ಭವದ್ವೇಷಿಣೀಂ ನಮೋಸ್ತುತೆ ವ್ಯಾಸ ವಿಶಾಲಬುದ್ಧೇ ಪುಲ್ಲಾರವಿಂದಾಯತಪತ್ರನೇತ್ರ ಯೇನ ತ್ವಯಾ ಭಾರತತೈಲಪೂರ್ಣಃ ಪ್ರಜ್ವಾಲಿತೋ ಜ್ಞಾನಮಯಪ್ರದೀಪಃ ಪ್ರಪನ್ನಪಾರಿಜಾತಾಯ ಸ್ತೋತ್ರವೇತ್ರೈಕಪಾಣಯೇ ಜ್ಞಾನಮುದ್ರಾಯ ಕೃಷ್ಣಾಯ ಗೀತಾಮೃತದುಹೇ ನಮಃ. एकैकस्मिन् अध्याये कृष्णः एकैकं विषयम् अर्जुनाय बोधयति, मार्गदर्शनं च ददाति. धर्मः, अर्थः, कामः, मोक्षश्च इति चतुर्विधः पुरुषार्थाः. मोक्षं साधयितुम् अनेके मार्गाः सन्ति. कर्मयोगः, ध्यानयोगः, भक्तियोगः इत्यादीनि. एतेषु मार्गेषु उत्कृष्टः.
कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागः कुर्यादात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षवर्षभयोद्वेगै मुक्तो यस्य च मे प्रियः अनपेक्षशुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः एतद्धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु। मित्राणि, अस्माभिः केवल श्लोकाः कथिताः, इदानीं तु अर्थमपि किञ्चित् कथयामः वा? वयं सर्वे अस्य अध्यायस्य अर्थमपि किञ्चित् वदामः। अस्मिन् अध्याये भक्तेः महात्म्यम् उक्तम्। भक्तिः ईश्वरसाक्षात्कारस्य मुख्यं साधनम् अस्ति। भक्त्या भगवान् प्रसन्नः भवति। एतत् सर्वम् अभ्यासेन एव सम्भवति। आम्, सत्यम्। यस्मात् जगत् न बिभेति यः अक्रोधः अनुद्विग्नः भवति स एव भगवतः पूजा इति मत्वा ये कार्याणि कुर्वन्ति तान् संसारसागरात् भगवान् तारयति। फलत्यागपूर्विका भक्तिरेव गरीयसी इति श्रीकृष्णस्य मतम्। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। तर्हि वयं सर्वे कृष्णस्य वचनानुसारेण भक्तिमार्गम् अनुसृत्य जितेन्द्रियाः भूत्वा जीवने औन्नत्यं प्राप्तुं प्रयत्नं कुर्मः। वसुदेवसुतं देवं कंसचाणूरमर्दनम्